राम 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 नमस्सर्वेभ्यः श्री गुरुभ्यो नमः. Let us start the class now. We'll start with the Dhyana Shlokam. Shri Vidya Balakrishnan, you can tell the Dhyana Shloka. यामेव विधोयन्ति यः पादारविन्दं पुरः यन्नारभते स्तुतिसंनियतं त्यक्त्वा कटाक्षच्छविन् कामाक्ष्यां मृदुलस्मितां शूलहरिज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधारभिः नन्दवीचीमयी. Padma Srinivasan, 1, 2, 3. अथ आर्याष्टकम् कारणपरचिद्रूपा काञ्चीपुरसीम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गला काश्मीरस्तबककोमलाङ्गलता काञ्चीनिलयं करधृतकोदण्डबाणसृणिपाशं कठिनसतनभरनम्रं कैवल्यानन्दकन्दवमलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे सुचरित सुलभा चित्तं शिशिरयतु चित्सुखाधारा. Okay, next is Nirmala Srinivasan, you can unmute. One more thing I want to tell you. Before raising hands, you should have practiced the last 1 week. You must have practiced all the shlokas. Okay, you should hear whatever we are teaching in the class through YouTube or whatever media you are having, and then you should read without mistakes. You should try to read at least. Okay, you have to practice. Then only raising hand would be worth. Okay. Namaste Nirmala Srinivasan. Bhagini. 3 shlokas. Next 3 shlokas. कुटिलकचं कटिनकुचं कन्दस्मितकान्तिकुङ्कुमछायं कुरुते विहृतिं काञ्च कुलपर्वत सार्वभौम सर्वस्वं पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामचेतारं परया काञ्चीपुरया पर्वतपरया यकीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया. Okay, good. I have to see to the letters Mahaprananda next time. Okay. Vasanta Raji. ऐश्वर्यबिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं चकास्ति निगमानाम् शितकम्पासीमानां शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयामाध्यामारूढयौवनाटोपाम् आगमवतं सकलिकामानन्दाद्वैतकन्दलीं वन्दे. तुङ्गाभिरामकुशपरशृङ्गारितमाश्रयामि काञ्चिगतं गङ्गाधर परतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम्. Next shloka. काञ्चीरत्नविभूषां कामपि कन्दर्प
सर्पसूतिकापाङ्गीं परमां कलामुपासे परशिव वामाङ्कपीठिकासीनाम् Next. चराणां कोरखितदृष्टिपातानां केलीवनं मनो मे केषाञ्चित् भवतु चिद्विलासानाम्. Okay, good. Maithili is over. Lalita Krishnamurthy. आमृततरुमूलवसतेः आदिमपुरुषस्य नयन पीयूषम् आराब्ध यौवनोत्सवम् आम्नायारकस्य मन्तरमवलम्बे अधिकाञ्चि परयोगिभिः आदिमपरपीडसीमि दृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन अंकितशङ्करदेहाम् अङ्गुरिदोरोजकङ्कणश्लेषैः अधिकाञ्चि नित्यतरुणीं भद्राक्षं काञ्चिदद्भुतां बालाम्. Few places you missed some letters. You have to listen properly. Okay. Next time you can practice and tell properly. Jayanti, unmute yourself. Namaskaram, Mami. Start. Madhura dhanusha mahidhara janusha nandami surabhibana jusha chidvapusha kanchipure keli jusha bandhu jiva kantimusha. Next sloka. Madhurasmitena ramate mamsalakucha bhara sandagama भारमन्दगमनेन मध्ये काञ्चि मनो मे मनसि ज साम्राज्यगर्वबीजेन. Next. धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीं अम्बुमयीमिन्दुमयीं अम्भामनुकम्पमादिमामीक्षे. Saraswati. लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यं श्वेतामन्धरहसिते साता मध्ये तवाग्मनोतीता सीतालोचनपाते स्फीता कुजसीं निशाश्वती माता पुरतकदानुकरवे पुरवैरि विमर्ध पुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्य सरस परिपाटीम्. Okay. Sloka. 22. पुरन्द्रे पुंकित कन्धर्प संपदा वपुषा पुलनिचरे कंपायाः पुरमथनं पुलकलिचुलितं तनिमाद्वैतवलग्रुणारुण संप्रदाय तनुलेकं तटसीमलिकम्पायाः तरुणिम सर्वस्व माध्यमद्राक्षम् पौष्टिककर्म विपाकं पौस्तशरं सवितीम्नि कम्पायाः अद्राक्षमात्तयौवनम् अभ्युदयं कञ्चिदर्धश शिमूलेः शशिमौलेः. शिमूलेः. Next, Pushpa. धन्यवादः भगिनी. Namaste, madam. Namaste. Start. You can start. 15th one, 25th. Yeah. संश्रित कांची देशे
सरसिज दौर्भाग्य जाग्रदुत्तम से संविन्मये विलीये सारस्वत पुरुषकार साम्राज्ये मोदित मधुकर विशिखं स्वादिमसमुदाय सारकोदण्डम् आदृत काञ्चीखेलनम् आदिममारण्य भेदमाकलये उररीकृत काञ्चीपुरीम् उषनिषधरविन्दकुहर मधुधाराम् उन्नम्रस्तनकशकलशीम् उत्सवलहरीमुपास्महे शम्भोः। येन शिशुदीर्घलोचनं येन परिपन्ति सन्ततं पचताम् एकां प्रणादजीवितम् एवं वद दूरमेकमवलम्बे स्मयमानमुखं काञ्चीम् अयमानं कमपि देवतापेतं दयमानं वीक्ष्य मुहुः वयमानन्तामृतौ मग्नाः उदुगजुषि काञ्चिदेशे कुमुदतपो राशिबाहशेखरिते कुरुते मनोविहारं कुलगिरिपरिप्रुडकुलैकमणिदीपे। Okay, next. वीक्षे महि काञ्चीपुरे विपुलस्तनकलशकरिम परवसितम् विद्रुमसहचरदेहम् विभ्रमसमवायसारसन्नाहम् गुरुविन्दगोत्रगात्रम् कूलच्चरम्. Shiva, it's not Guruvinda, Kuruvinda, okay? Yes, ma'am. Kuruvindagotragatram कूलच्चरं कमपि नौमि कम्बायाः कूलङ्कषकुशकुम्भं कुसुमायुधवीर्यसारसंरम्भम् उन्मलितकुशकिशोरैः पूर्वानैः काञ्चिदेशसौहार्दम् कुङ्कुमशोनैर्निशितं कुशलपथं शम्भु सुकृतसंभारैः. 34, 35, 36. Start. अंकितकचेन केनचित् अन्धं कर्णौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्ज्याम् ऊरीकरोमि सन्ततमूष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम् अंकुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसल्लापसारयादार्ढ्यम्. Yatharthyam. You have to listen properly for the recordings, okay? Yatharthyam. Without practice, nobody won't get it properly, okay? Okay. Next one is Gomulata Subramaniam. Okay. Gurubhyo Namaha. Yeah. Ankuritastanakoraham Ankalankaram. Which sloka are you telling? 37 sloka you have. You have to tell 37. You have to listen to the previous participant, right? The next sloka you have to continue. Okay, start. Punchita karunamudra Punchita karunamutanchita Sinchita mani kanchi kimapi Kanchipure Manjarita mridulahasam Pincharadanurchi pinaki mooladhanam. This sloka you told all jakara as chakara. In this sloka, 37th sloka, you have told all jakaras as chakara. You have to practice for the next time properly, okay? Continue. 38.
लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लोह्यमानाय लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरसिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्धैर्ममास्तु सारूप्यम्. Okay. Next time you have to practice a lot. Okay. Next, Ji, ma'am. Madhuri. You can start. वदनारविन्दवक्षो वामाङ्कतटी वशं वदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षि Next. बाधाकरीं भवाब्धेः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः Next. कलयाम्यन्तः शशधरकलयाङ्कितमौलिम् अमलचिद्विलयाम् अलयाम् आगमपीठीनिलयाम् वलयाङ्कसुन्दरीमम्बाम्. Okay. First line, last Chidvalayam. Chidvilayam you told. Okay. You have to correct yourself. Okay. We'll move on to the panelists now. Next week I'll call again for the practice session. Okay. Now Soumya Ramesh, you can continue the next 3 shlokas. शर्वादिपरमसाधक गुर्वानीताय कामपीठजुषे सर्वाकृतये शोणिमगर्वायास्मै समर्प्यते हृदयम्. Continue. समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किन्नु तादात्म्यम्. जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षि बन्धो यदि भवति पुनः सिन्धोरम्भः सुबम्भ्रमीति शिला. Okay. Sri Vidya Balakrishnan, you can continue the next 3 shlokas. I have finished 48, I suppose. Am I right? Yeah. Okay. Start. कुण्डली कुमारी कुटिले चण्डी चराचर सवित्रि चामुण्डे निनिधारिणि गुह्ये गुरुमूर्ते त्वान्नमामि कामाक्षि अभिधाकृतिर्भिदाकृतिः अभिधाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्. Repeat the shloka again. अभिधाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्. Next. शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताक्तुरुचाः इनं भवनममित्रं मित्रं
च युवति बिम्बोत्तम्. Okay, you can repeat the shloka. Next shloka. Okay, Shridya. Okay. Kama Kama, kama, Paripanthi paripanthi, paripanthi, Kamini kamini, kamini, Kama Paripanthi Kamini kama paripanthi, kamini, kama paripanthi, kamini, Kameshwari kameshwari, kameshwari, Kamapitha kamapitha, kamapitha, Madhyagate madhyagate, madhyagate, Kamapitha Madhyagate kamapitha madhyagate, kamapitha madhyagate, Kameshwari Kamapitha Madhyagate कामेश्वरि कामपीठमध्यगते, कामेश्वरि कामपीठमध्यगते, Kamadugha कामदुग्धा, कामदुग्धा, Bhavakamale भवकमले, भवकमले, Kamadugha Bhavakamale कामदुग्धा भवकमले, कामदुग्धा भवकमले, Kamakale कामकले, कामकले, Kamakoti कामकोटि, कामकोटि, Kamakshi कामाक्षि, कामाक्षि, Kamakale Kamakoti Kamakshi कामकले, कामकोटि, कामाक्षि, कामकले, कामकोटि, कामाक्षि. Okay, you repeat the shloka. कामपरिपन्थि कामिनि कामेश्वरि कामपीठमध्यगते, कामदुग्धा भवकमले, कामकले, कामकोटि, कामाक्षि. Recite the same shloka, Soumya. कामपरिपन्थि कामिनि कामेश्वरि कामपीठमध्यगते, कामदुघा भवकमले, कामकले, कामकोटि, कामाक्षि. Okay, you can repeat the next shloka. Madhye hridayam, मध्ये हृदयं, मध्ये हृदयं, Madhye nitilam, मध्ये निटिलं, मध्ये निटिलं, Madhye hridayam, Madhye nitilam, मध्ये हृदयं, मध्ये निटिलं, मध्ये हृदयं, मध्ये निटिलं, Madhye मध्ये, मध्ये, Shiropi शिरोपि, शिरोपि, Vastavyam वास्तव्यां, वास्तव्यां, Madhye Shiropi Vastavyam मध्ये शिरोपि वास्तव्यां, मध्ये शिरोपि वास्तव्यां, Chandakara चण्डकर,
ಚಂಡಕರ ಶಕ್ರ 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 ಕಾರ್ಮುಕ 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 ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂದ್ರ ಸಮಾಭಾಂ ಚಂದ್ರ ಸಮಾಭಾಂ ಚಂದ್ರ ಸಮಾಭಾಂ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂದ್ರ ಸಮಾಭಾಂ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂದ್ರ ಸಮಾಭಾಂ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂದ್ರ ಸಮಾಭಾಂ ನಮಾಮಿ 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 ಕಾಮಾಕ್ಷೀಂ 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 ನಮಾಮಿ ಕಾಮಾಕ್ಷೀಂ ನಮಾಮಿ ಕಾಮಾಕ್ಷೀಂ ನಮಾಮಿ ಕಾಮಾಕ್ಷೀಂ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂದ್ರ ಸಮಾಭಾಂ ನಮಾಮಿ ಕಾಮಾಕ್ಷೀಂ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂದ್ರ ಸಮಾಭಾನ್ ನಮಾಮಿ ಕಾಮಾಕ್ಷೀಂ ಚಂಡಕರ ಶಕ್ರ ಕಾರ್ಮುಕ ಚಂದ್ರ ಸಮಾಭಾನ್ ನಮಾಮಿ ಕಾಮಾಕ್ಷೀಂ. Recite the shloka. मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकर शक्रकार्मुक चन्द्रसमाभान् नमामि कामाक्षीम्. Okay, now repeat the shloka, Bharti Gopal. मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुकचन्द्रसमाभां नमामि कामाक्षीम्. Okay, you can repeat the next shloka. 51. Adhikanchi अधिकाञ्ची अधिकाञ्ची केलिलोलैः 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 अधिकाञ्चि केलिलोलैः अधिकाञ्ची केलिलोलैः अधिकाञ्ची केलिलोलैः अखिलागम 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 यन्त्रतन्त्र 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 मन्त्रमयैः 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 अखिलागम यन्त्रतन्त्र मन्त्रमयैः अखिलागम यन्त्रतन्त्र मन्त्रमयैः अखिलागम यन्त्रतन्त्र मन्त्रमयैः अतिशीतम् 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 मम मानसम् मम मानसं मम मानसम् अतिशीतं मम मानसम् अतिशीतं मम मानसम् अतिशीतं मम मानसम् असम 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 शरद्रोहि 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 असम शरद्रोहि असम शरद्रोहि असम शरद्रोहि
जीवनोपायैः असमशरद्रोहि जीवनोपायैः Okay, you can tell the shloka. अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः. Okay, from next time onwards, you can switch on your video also. Okay. Shri Vidya, you can repeat the shloka. अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः. Okay, good. Next 52. Shri Vidya can repeat. Nandati. नन्दति नन्दति मम हृदि मम हृदि मम हृदि काचन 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 नन्दति मम हृदि काचन नन्दति मम हृदि काचन. Ma Bharati, you have to unmute mute yourself. Shri Vidya, you can repeat. नन्दति मम हृदि काचन नन्दति Tell. नन्दति मम हृदि काचन मन्दिरयन्ती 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 निरन्तरं निरन्तरं निवर्तनं काञ्चीं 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 मन्दिरयन्ती निरन्तरं काञ्चीं मन्दिरयन्ती निरन्तरं काञ्चीं मन्दिरयन्ती निरन्तरं काञ्चीम्. इन्दुरवि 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 मण्डलकुचा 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 इन्दुरवि मण्डलकुचा इन्दुरवि मण्डलकुचा इन्दुरवि मण्डलकुचा बिन्दु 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 वियन्नाद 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 परिणता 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 बिन्दु वियन्नाद परिणता बिन्दु वियन्नाद परिणता बिन्दु वियन्नाद परिणता तरुणी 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 बिन्दु वियन्नाद परिणता तरुणी बिन्दु वियन्नाद परिणता तरुणी बिन्दु वियन्नाद परिणता तरुणी. Recite the shloka. नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नाद परिणता तरुणी. Soumya can repeat the shloka. नन्दित मम हृदि काचन
मन्दिरयन्ती निरन्तरं Repeat the first pada. नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी. Okay, repeat the shloka. Next shloka. 53. Shampalata. शम्पालता शम्पालता Savarnam. सवर्णं सवर्णं Shampalata Savarnam. शम्पालता सवर्णं शम्पालता सवर्णं Sampadayitum. सम्पादयितुं सम्पादयितुं Bhavajvara. भवज्वर भवज्वर Chikitsam. चिकित्सां चिकित्सां Sampadayitum bhavajvara chikitsam. सम्पादयितुं भवज्वरचिकित्सां सम्पादयितुं भवज्वरचिकित्सां Limpami. लिम्पामि लिम्पामि Manasi kinchana. मनसि किञ्चन मनसि किञ्चन Limpami manasi kinchana. लिम्पामि मनसि किञ्चन लिम्पामि मनसि किञ्चन Kampatatarohi. कम्पातटरोहि कम्पातटरोहि Siddha. सिद्ध सिद्ध Bhaishajyam. भैषज्यं भैषज्यं Siddha bhaishajyam. सिद्धभैषज्यं सिद्धभैषज्यं Kampatatarohi siddha bhaishajyam. कम्पातटरोहि सिद्धभैषज्यं कम्पातटरोहि सिद्धभैषज्यं Recite this shloka. शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्. Okay. Next, repeat this same shloka. Bharati. शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्. Okay. 54th shloka, I can repeat. 54, Aishwarya. Anumita. अनुमित अनुमित Kucha kaఠిన్యాం. कुचकाठिन्याम् कुचकाठिन्याम् Anumita kucha kaఠిన్యాం. अनुमित कुचकाठिन्याम् अनुमित कुचकाठिन्याम् Adhivakshah. अधिवक्षः अधिवक्षः Pīఠam. पीठम् पीठम्
अधिवक्षः पीठम् अधिवक्षः पीठम् अधिवक्षः पीठम् अङ्गजन्म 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 रिपोः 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 अधिवक्षः पीठमङ्गजन्म रिपोः अधिवक्षः पीठमङ्गजन्म रिपोः अधिवक्षः पीठमङ्गजन्म रिपोः आनन्ददाम् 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 भजेताम् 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 आनन्ददाम् भजेताम् आनन्ददाम् भजेताम् आनन्ददाम् भजेताम् आनङ्गब्रह्म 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 तत्त्व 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 ब्रह्मतत्त्व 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 बोधिसिराम् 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 आनङ्गब्रह्मतत्त्व बोधिसिराम् आनङ्गब्रह्मतत्त्व बोधिसिराम् आनङ्गब्रह्मतत्त्व बोधिसिराम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्म रिपोः आनन्ददाम् भजेताम् आनङ्गब्रह्मतत्त्व बोधिसिराम् Srividya, you can repeat the shloka. अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्म रिपोः आनन्ददाम् भजेताम् आनङ्गब्रह्मतत्त्वबोधिसिराम्. Good. 55th shloka. ऐक्षिषि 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 पाशाङ्कुश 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 धर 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 पाशाङ्कुशधर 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 हस्तान्तां हस्तान्तं हस्तान्तं हस्तान्तम् ऐक्षिषि पाशाङ्कुशधर हस्तान्तम् ऐक्षिषि पाशाङ्कुशधर हस्तान्तम् ऐक्षिषि पाशाङ्कुशधर हस्तान्तम् विस्मयार्ह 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 वृत्तान्तं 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 विस्मयार्ह वृत्तान्तं विस्मयार्ह वृत्तान्तं विस्मयार्ह वृत्तान्तम् अधिकाञ्ची अधिकाञ्चि अधिकाञ्चि निगमवाचाम् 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 अधिकाञ्चि निगमवाचाम्
अधिकाञ्चि निगमवाचा अधिकाञ्चि निगमवाचा सिद्धान्तं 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 शूलपाणि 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 शुद्धान्तं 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 सिद्धान्तं शूलपाणि शुद्धान्तं सिद्धान्तं शूलपाणि शुद्धान्तं सिद्धान्तं शूलपाणि शुद्धान्तम् Okay, recite this shloka. ऐक्षिशिपाशाङ्कुशधरास्तान्तं विस्मयार्थवृत्तान्तम् अधिकाञ्चि निगमवाचा सिद्धान्तं शूलपाणि शुद्धान्तम् Same shloka, repeat. Soumya. ऐक्षिशिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चि निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् 56th shloka. Next shloka you can repeat. Ahita আহিতা আহিতা विलासभङ्गीं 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 आहितविलासभङ्गीं আহিতविलासभङ्गीं আহিতविलासभङ्गीं आब्रह्म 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 स्तम्भ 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 शिल्प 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 कल्पनया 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 आब्रह्मस्तम्भशिल्पकल्पनया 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 आश्रित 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 काञ्चीमतुलां काञ्चीमतुलां काञ्चीमतुलाम् आश्रितकाञ्चीमतुलाम् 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 आद्याम् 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 विस्फूर्तिम् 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 आद्रिये विद्याम् आद्रिये विद्याम् आद्रिये विद्याम् आद्यां विस्फूर्तिमाद्रिये विद्याम् आद्यां विस्फूर्तिमाद्रिये विद्याम् आद्यां विस्फूर्तिमाद्रिये विद्याम् Okay, repeat full shloka. आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम्. Okay, now I'll ask few
participants to recite the shlokas which I've taught today. Let me see how much you have followed. Okay. Whomever I have not called. There's no name for this iPhone. Somebody have put iPhone. Savitri Gangadharan. Today's shloka. 49th shloka. Okay, Savitri Gangadharan allowed to talk. Okay. Savitri, you can unmute yourself and. No, you're not unmuting. Okay, fine. Anybody else have not told? Geeta, I think she has not told, no? Geeta Krishnamurthy. Geeta, you can. Is in unmute. गुरुभ्यो नमः Ah, राम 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 Geeta, you can start telling. Okay. 49 and 50. Geeta. Geeta will tell you. Okay. 49, 50. Shri. Kama paripanthi kamini कामेश्वरी कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटिकामाक्षि. Did you say something, Bhani? Yeah, good. Next shloka, you can tell. Next, ma. Please flip over. Okay. Yeah. Madhye hridayam madhye nitilam madhye shiropi vastavyam Chandakara Shakra Karmaka Chandra Samabha Namami Kamakshi. It is Karmuka. Okay, fine. Good. Oh, sorry. Next. Sorry. Purnima Vijay. You can unmute yourself and tell. Ram. Yeah, Ram. Tell. Start. अधिकाञ्चिको केलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमन्त्रैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ति निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी. Okay, fine. Kannan? Are you there? Ram Bhagini and Kamala Shankar. Ram. Okay. First Kannan, let him tell 2 shlokas. Then Kamala Shankar, okay. 2 shlokas. Okay? Nandati mama kritikachana. No. Kannan, okay. You have to 53. Okay. Sampalata savarnam sampadayitum bavad varachiki Sam limpami manasi kinchana kampatakarohi siddha vaishab sajjam. Next shloka. Wait. Kannan, next let Kamala tell. Okay? Okay. 54th shloka, Kamala. अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनन्दब्रह्म तत्त्वबोधिसिराम्. Okay, wait, Kamala, wait. I'll call next person. You have told very nicely. Okay. Rajeshwari. Thank you. ऐक्षिशिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्ची निगमवाच
आम् सिद्धान्तं शूलपानिशुद्धान्तम्. Okay, good. Hrasva Dirgha, you have to take care. Lata Chandrasekhar, next shloka. आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम्. Okay, good. I'm trying to call out all the participants, whoever has raised, who are raising the hands, but you might miss every day. I can't call all the people also. Okay, so you keep revising at home. You sit before Kamakshi and practice for some time. Okay, and whenever it's possible, you keep hearing. I think we've sent in the WhatsApp group the child's Sri Vidya's recitation. That's also correct, fully correct. Okay, you can hear that continuously, all the 40 shlokas. I might be recording later, and all the recordings would be put in the site, I think. Okay, that will be later. Now you keep listening to the whatever classes has been over, and also the continuous recitation till 40 shlokas. Sri Vidyas has been sent to the WhatsApp group. Okay, any other questions regarding this, you can tell me now. Okay, I think no doubts are there. We'll end the class now. You should be revising the shloka. That is the main point I'm telling you. You should not just raise the hands. You should revise the shlokas and raise the hand. Then only I can judge you or tell you whatever mistakes you're telling. Again and again, if you're not practicing and doing mistakes, then it will be useless if I call you. Okay, you should practice. That's it. Okay, Namasarvebhyaha, Shri Gurubhyo Namaha, Ram Ram Ram.